नमः शिवाय महान्यासमन्त्रपाठः प्रारम्भः शिवाय नमः ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः न शृण्वन्नोतिभिः सीदसाधनम् ॐ महागणपतये नमः अथ पञ्चाङ्गरुद्रन्यासः शिवाय नमः अथातः पञ्चाङ्गरुद्राणान्यासपूर्वकम् जपहोमार्चनाभिषेकविधिम् व्याख्यास्यामः नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यात इषुः शिवतमा शिवम् बभूवते धनुः शिवाशरव्यायातवतया नो रुद्रमृडया खं खं घं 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 यरलवशसहो ॐ नमो भगवते रुद्राय पूर्वाङ्गरुद्राय नमः अपैतु मृत्युरमृतन्नागन्वैवस्वतो नो अभयं कृणोतु पर्णम् वनस्पतेरिवाभिनशीयतागुम् रयिः स च तान्नः शचीपतिः छं छं झं झञ्झम् यरलवशसहो ॐ नमो भगवते रुद्राय दक्षिणाङ्गरुद्राय नमः निधनपतये नमः निधनपतान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गग्स्थापयति पाणिमन्त्रम् पवित्रम् ठं ठं ढं ढं नम् यरलवशसहो ॐ नमो भगवते रुद्राय पश्चिमाङ्गरुद्राय नमः यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु थं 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 धं नम् यरलवशसहो ॐ नमो भगवते रुद्राय उत्तराङ्गरुद्राय नमः प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि फं फं भं भं मम् यरलवशसहो ॐ नमो भगवते रुद्राय ऊर्ध्वाङ्गरुद्राय नमः